अभिवादये अहमस्मि लता अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। जम्मू कश्मीरे विधानसभा निर्वाचनस्य द्वितीय चरणाय षड्विंशति आसनेषु अद्य मतदानम्। उमर अब्दुल्ला सहितं नवत्रिंशदधिकद्विशत प्रत्याशिनां राजनीतिकः भाग्य निर्णयः भविष्यति। हरियाणा राज्ये निर्वाचन प्रचारः सवेगं जायमानः। प्रधानमंत्री नरेन्द्र मोदी अद्य सोनीपत स्थलस्य गुहाना स्थले विशाल जनसभां संबोधयेत्। नितिन गडकरी इत्येषः अपि संबोधयेत् जनसभात्रयम्। तावत् बसपा इति दलस्य प्रमुखा मायावती अपि कुर्यात् निर्वाचन प्रचारम्। कांग्रेस दलं समेत्य अन्य दलैः अपि क्रियते राज्ये अनुक्रमं प्रचारः। उपराष्ट्रपतिः जगदीप धनखड़ इत्येषः ग्रेटर नोएडा स्थले आयोज्यमानस्य उद्यमीनां महाकुंभस्य यूपी इंटरनेशनल ट्रेड शो 2.0 इत्येतस्य कुर्यात् शुभारंभम्। सप्तति देशानां प्रायः 350 उद्यमिनः सम्मिलिताः भवन्ति। पंडित दीनदयाल उपाध्यायस्य अष्टाधिकैकशततमीं जयन्तीं परिपालयति कृतज्ञं राष्ट्रम्। उपराष्ट्रपतिः जगदीप धनखड़वर्यः सीकर स्थले दीनदयालवर्यस्य प्रतिमायाः कुर्यात् अनावरणम्। तावत् भाजपेति दलस्य अध्यक्षः जेपी नड्डाः स्वास्थ्य परीक्षण शिविरस्य कुर्यात् शुभारंभम्। श्रीलंका देशे राष्ट्रपतिपदं संभालितवान् अनुराग कुमारा दिसानायके इत्येषः देशे कृतवान् बृहत्तमां घोषणां। देशस्य संसदः भग्नतापरः निर्णयः। नवंबर मासस्य 14 दिनांके भविष्यति संसदीयं निर्वाचनम्। वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी संयुक्त राज्य अमेरिकायाः त्रिदिवसीयायाः सफल यात्रायाः अनन्तरं भारतं प्रत्यागतः। प्रधानमंत्री तत्र क्वाड सम्मेलने सहभागम् अकरोत्। तत्रैव संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिं जो बाइडेन समेत्य अनेकेषां देशानां राष्ट्राध्यक्षान् अपि अमिलत्। तत्र असौ भारतीयं समुदायम् अपि संबोधितवान्। सहैव संयुक्त राष्ट्र महासभायां समिट ऑफ द फ्यूचर इत्येतत् हि शिखर सम्मेलनं संबोधितवान् प्रधानमंत्री। हरियाणा विधानसभा निर्वाचनम् उद्दिश्य प्रचारः तीव्रः जायमानः अस्ति। समेषां राजनीतिक दलानां वरिष्ठाः प्रचारकाः मतदातॄन् स्वपक्षे मतदानं कर्तुं सर्वात्मना प्रयतन्ते। तावत् प्रचारक्रमे एतस्मिन् प्रधानमंत्री नरेन्द्र मोदी अद्य सोनीपत स्थलस्य गोहाना क्षेत्रे भाजपेति दलपक्षतः निर्वाचन जनसभां संबोधयेत्। हरियाणा राज्ये आगामि विधानसभा निर्वाचनानि आलक्ष्य एषा जनसभा महत्वपूर्णा अस्ति इति कथ्यते। प्रधानमंत्रिणः मोदिनः एतस्मै जनसभा योजनाय सकलाः सज्जताः सम्पूरितं गताः। प्रधानमंत्रिणः जनसभा योजनम् आलक्ष्य राज्ये सुदृढाः सुरक्षा व्यवस्थाः उपकल्पिताः सन्ति। अवधेयं यत् हरियाणा राज्ये 90 सदस्यीय विधानसभायै अक्टूबर मासस्य 5 दिनांके मतदानं भविष्यति। जम्मू कश्मीरे विधानसभा निर्वाचन क्रमे द्वितीय चरणाय 26 विधानसभासनेषु अद्य मतदानं भवेत्। एतस्मिन् चरणे पूर्व मुख्यमन्त्रिणः उमर अब्दुल्ला इत्यस्य जेकेपीसीसी इत्येतत् दलाध्यक्षस्य तारिक हामिद कर्रा इत्यस्य अथ भाजपेति दलस्य जम्मू कश्मीर प्रमुखस्य रविन्दर रैना इत्यस्य च भाग्य निर्णयः भवेत्। एतान् त्रीन् समेत्य 39,200 प्रत्याशिनामपि भाग्य निर्णयः अद्य निर्धारितः स्यात्। द्वितीय चरणे जम्मू इत्यस्य रियासी रजौरी पुंछ क्षेत्रेषु अथ कश्मीरोपत्यकायाः श्रीनगर बडगाम जनपदयोः मतदानं भवेत्। शान्तिपूर्णाय निष्पक्ष मतदानाय च प्रशासनेन सुरक्षायाः सुदृढाः व्यवस्थाः कृताः सन्ति। तत्रैव तृतीयाय अन्तिमाय च चरणाय सर्वदलानि निर्वाचन प्रचारं तीव्रम् अकुर्वन्। जम्मू कश्मीरे तृतीय चरणे 40 विधानसभासनेषु मतदानं अक्टूबर मासस्य प्रथमे दिनांके भविष्यति।
केन्द्रीयः गृहमन्त्री अमितशाहः महाराष्ट्रयात्रायाम् अस्ति। तत्र असौ अद्य नासिक कोल्हापुरस्थलयोः भाजपेति कार्यकर्तृभिः समं मन्त्रणां समाचरेत्। अत्रान्तरे अमितशाहः आगामिनं विधानसभानिर्वाचनार्थं दलेन समं निर्वाचनसज्जतायाः समीक्षां कुर्यात्। तत्र आगामिनः विधानसभानिर्वाचनात् प्राक् अमितशाहः मंगलवासरे अर्थात् गतदिने नागपुर छत्रपति संभाजीनगरयोः यात्रां समाचरितवान्। उपराष्ट्रपतिः जगदीप धनखड़ इत्येषः ग्रेटर नोएडा स्थले आयोज्यमानस्य उद्यमीनां महाकुंभस्य यूपी इंटरनेशनल ट्रेड शो 2.0 इत्येतस्य शुभारंभं कुर्यात्। एतस्मिन् कार्यक्रमे मुख्यमंत्री योगी आदित्यनाथः, केन्द्रीय मंत्री जीतन राम मांझीः, प्रदेशस्य औद्योगिक विकास मंत्री नंद गोपाल गुप्ता नंदी अथ वियतनाम देशस्य राजदूतः गुयेन थान इत्यसौ च सम्मिलिताः भवेयुः। ऐषमः ट्रेड शो इत्येतस्मिन् सहभागी देशः वियतनाम देशः अस्ति। तत्र सप्तति देशानां प्रायः 130 उद्यमिनः सम्मिलिताः भवेयुः इति सूचना अस्ति अवाप्ता। उपराष्ट्रपतिः जगदीप धनखड़वर्यः अद्य राजस्थानस्य सीकर स्थलं गच्छेत्। स्वीयायां एकदिवसीय यात्रायां उपराष्ट्रपतिः धनखड़वर्यः सीकर स्थिते पंडित दीनदयाल उपाध्याय शेखावाटी विश्वविद्यालये पंडित दीनदयाल उपाध्यायवर्यस्य 88वीं जयन्तीम् आलक्ष्य तदीयायाः प्रतिमायाः अनावरणं कुर्यात्। सीकर इत्यत्र एव उपराष्ट्रपतिः पंडित दीनदयाल उपाध्याय समिति उद्यान इत्येतस्य उद्यानमपि कुर्यात् उद्घाटनम्। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः उत्तर प्रदेशस्य ओबीसी इति अन्य पश्चवर्ति वर्ग राज्ययोगस्य नवनियुक्तेन अध्यक्षेण अथ उपाध्यक्षैः सह उपवेशनं कृतवान्। मुख्यमंत्री योगी उक्तवान् यद् विगतेषु सार्धसप्तवर्षेषु प्रशासनद्वारा कृतैः प्रयासैः अन्य पश्चवर्ति समाजः मुख्यधारायां स्थानम् अवाप्नोत्। ओडीओपी अथ विश्वकर्मा श्रम सम्मान प्रभृति योजनानां केन्द्रे मुख्यभूतः ओबीसी इति अन्य पश्चवर्ति समाजः एव अस्ति। प्रशासनस्य लाभार्थिपराः योजनाः भवेयुः। आरक्षण प्रभृतयः संवैधानिकानां अधिकाराणां लाभः वा वर्तमान प्रशासनम् ओबीसी इति अन्य पश्चवर्ति समाजाय पूर्णलाभं प्रददाति। झारखंड राज्ये विधानसभा निर्वाचन दिनांकस्य शीघ्रमेव घोषणा भविष्यति। तावत् निर्वाचन आयोगस्य दलेन मुख्य निर्वाचन आयुक्तस्य राजीव कुमारस्य नेतृत्वे झारखंड राज्ये दिनद्वयं यावत् विधानसभा निर्वाचनस्य सज्जतानां समीक्षा समाचरिता। अत्रांतरे राजनीतिक दलानां प्रतिनिधिभिः प्रमुखैः सम्बद्धाधिकरणैः अथ प्रशासनस्य अधिकारिभिः समं निर्वाचन विषये विमर्शः सञ्जातः। भारतीयं निर्वाचनायोगदलं झारखंड राज्ये आयोजयिष्यमाणां विधानसभा निर्वाचन सज्जताम् उद्दिश्य सन्तोषं प्रकटितवत्। तावत् मुख्य निर्वाचन आयुक्तः राजीव कुमारः उक्तवान् यत् झारखंड राज्ये निष्पक्षं शान्तिपूर्णं च निर्वाचनं भवेत्, तदर्थं आयोगः प्रतिबद्धः अस्ति। सभी एनफोर्समेंट एजेंसीज के साथ मीटिंग की, डीसीज एसपीज के साथ मीटिंग की, सबको ये बहुत ही स्पष्ट निर्देश दिए गए हैं, बहुत ही स्पष्ट निर्देश दिए गए हैं कि पूरा इलेक्शन जो है फ्री फेयर और इंड्यूसमेंट फ्री होना चाहिए, सभी पार्टीज को लेवल प्लेइंग फील्ड मिलनी चाहिए। ऐसा नहीं कि कोई ऊपर कोई नीचे, सबको बराबर रास्ता बराबर जगह मिलनी चाहिए जैसे कि हमने जनरल चुनाव के समय दी थी। और चुनाव बिल्कुल निष्पक्ष हो, समय से हो, अच्छे से हो, इसके लिए सबको डायरेक्शन दी। विश्व हिंदू परिषदः अथ राष्ट्रीय स्वयं सेवक संघस्य केन्द्रीय मार्गदर्शन परिषदः एकं महत्वपूर्णम् उपवेशनं तिरुपति नगरे आयोजितं गतम्। अत्र उपवेशने तेलुगु राज्यद्वयस्य भूयोपि 20 मठाधीशाः धर्मगुरवः सहभागितां समाचरितवन्तः। अत्र उपवेशने हिंदू सनातन धर्मस्य अधिविश्वं प्रसारमुद्दिश्य धार्मिक समुदायेषु एकतायाः आवश्यकता विषये सविस्तरं चर्चा समाचरिता। तिरुमाला मोदक प्रकरणे चर्चां कुर्वन्तः तत्र उपस्थिताः पदाधिकारिणः संताः च उक्तवन्तः यत् एषः कोटिशः हिंदू धर्मावलम्बिनां कृते चिन्ताकुलः विषयः अस्ति।
प्रवर्तमानमासे राष्ट्रिय पोषण मासः आयोज्यमानः अस्ति। एतस्मिन् क्रमे हरियाणा राज्यस्य कुरुक्षेत्र स्थले अपि स्वास्थ्य पोषण स्वच्छता विषये व्यापकः प्रचार प्रसारः समाचर्यमानः अस्ति। कुरुक्षेत्रस्य अतिरिक्तोपायुक्तः सोनू भट्टः उक्तवान् यत् एतस्य अभियानस्य अन्तर्गतं विभिन्नैः विभागैः क्रियमाणेन सक्रिय सहभागिताद्वारा स्वीकारात्मक परिणामाः प्राप्नुवन्ति। ध्येयं यत् राष्ट्रिय पोषण मासायोजनस्य उद्देश्यं स्वास्थ्य पोषणे जागरूकता वर्धनम् अस्ति। श्रीलंका देशे राष्ट्रपति पदं संभालितवान् अनुराग कुमारा दिसानायके इत्येषः देशे बृहत्तमां एकां घोषणां कृतवान्। एतदनु देशस्य संसदः भग्नता परं निर्णयम् असौ उद्घोषितवान्। नवंबर मासस्य चतुर्दशे दिनांके तावत् श्रीलंका देशे मध्यावधिकं संसदीयं निर्वाचनं भविष्यति इति विशिष्टम्। संयुक्त राष्ट्र महासचिवेन एंटोनियो गुटेरेस इत्यनेन संयुक्त राष्ट्र महासभायां संबोधनं कृतम्। स्वीये संबोधने असौ गाजा, लेबनान, सुडान, यूक्रेन इत्येतेषु स्थलेषु जायमानानां आक्रमणानां निन्दनम् अकरोत्। सहैव गुटेरेस इत्यसौ विश्वस्य नेतृन् आलक्ष्य भावमयं निवेदनमपि अकरोत्। गुटेरेस इत्येषः उक्तवान् यत् लेबनान देशः विध्वंसं सम्मुखीकरोति। लेबनान वासिनः इज़राइल वासिनः अथ विश्वं लेबनान देशस्य स्थितिं गाजावत् द्रष्टुं नैव कांक्षन्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।